ॐ श्रीगणेशाय नमः। अथ श्री तंत्रोक्त श्रीलक्ष्मी कवचम्। ॐ अस्य श्रीलक्ष्मी कवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीर्प्रीत्यर्थे पाठे विनियोगः। अथ स्तोत्रम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदा वतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्धात्री धनद्धात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तितम् भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणागलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्र धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्द्या च गर्भणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिम् संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चरणमध्यतः पठनाद्धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनाम् शृणुयाद्यः शत्रुबुद्ध्याद्वौ माशौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धान् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्येत पठनान् मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा तालपत्रके स्थापयेन्नियतं गेहे नाग्निचौर्यभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहूनां किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् इति श्री तंत्रोक्तं लक्ष्मी कवचं सम्पूर्णम्। श्रीलक्ष्मी चरणार्पणमस्तु।